ॐ श्री गणेशाय नमः। अथ श्री महामृत्युञ्जय स्तोत्रम् विनियोगः। ॐ अस्य श्री महामृत्युञ्जय स्तोत्रमन्त्रस्य श्री मार्कण्डेय ऋषिः अनुष्टुप् छन्दः। श्री मृत्युञ्जयो देवता गौरी शक्तिः मम सर्वारिष्ट समस्त मृत्यु शान्त्यर्थं सकलेश्वर प्राप्त्यर्थं जपे विनियोगः। अथ ध्यानम्। चन्द्रार्काग्नि विलोचनं स्मितमुखं पद्मद्वयान्त स्थितं मुद्रापाशमृगाक्षसत्रविलस्तपाणिं हिमांशुप्रभम् कोटिन्दुप्रगलत्सुधाप्लुततमं हारिदिभूषोज्ज्वलम् कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठं उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्रक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोदधूलितसर्वाङ्ग नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तं व्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति।
शिवसेनां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डे कृतं स्तोत्रं यः पठेच्छ वत्सन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगे पीडितं कर्मबन्धनैः। तावत्सवद्गतः प्राणस्त्वविचेतोऽहं सदा मृड इति विज्ञापये देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। अथ श्री शनिभार्यास्तोत्रम्। यः पुरा राज्यभ्रष्टाय ललाय प्रददो किल स्वप्ने सौरिः स्वं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णानजननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वये फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गे कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णरौद्रान्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुक्तः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कल्लही कंटकी च अपि अजामही शीतुरङ्गमा। नामानि शनिभार्यः नित्यं जपति यः पुमान् तस्य दुःखाः विनश्यन्ति सुखसौभाग्यं वर्धते। इति श्री शनिभार्यास्तोत्रं सम्पूर्णम्। अथ श्री एकादशमुख हनुमत्कवचं मौक्तं चागास्ति संहितां। लोपामुद्रोवाच
कुम्भोद्भवदया सिन्धो कृतं हनुमतः प्रभो यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दया कुरुम्पि प्राणनाथ वेदितोमुत्सहे कवचं वायुपुत्रस्य एकादश आत्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्यान्वितं वक्तुं प्रचकर्मे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाचः नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरी सदारत सनन्दाय च महच्चतुरानं भाषितं कवचं कामदं दिव्यं रक्षः कुल निर्वहणं सर्वसम्पत्प्रदानं पुण्यं मत्यनां मधुरस्वरे विनियोगः। ॐ अस्य श्री एकादशमुखी हनुमत्कवच मंत्रस्य सनन्दन ऋषिः आकर्षकात्मा एकादशमुखी श्री हनुमत देवता अनुष्ठुप छन्दः वायुसुत बीजं मम सकल कार्यार्थे प्रमुक्तः मम प्राणशक्ति वर्धनार्थे जपे वा पाठे विनियोगः। ॐ हृदयादिन्यासः। ॐ सर्वे हृद्याय नमः। ॐ सर्वे शिरिसे स्वाहा। ॐ स्वे शिखाय वोषट। ॐ स्फ्रीं क्वचाय हुम्। ॐ स्रवेन उत्सवत्रयै वोषट। ॐ स्रवेन कवचाय हुम्। अथ करन्यासः। ॐ स्वेन बीज शक्तिधृक् पातु शिरो मे पवनात्मजा अंगुष्ठाभ्यां नमः। ॐ क्रों बीज आत्मनाथनयोः पातु मां वानरेश्वरः खिलान्निभ्यां नमः। ॐ क्षं बीजरूप कर्णो मे सीताशोकनिवासनः मध्यमाभ्यां नमः। ॐ ग्लौं बीज वाच्यनासां मे लक्ष्मण प्राणप्रदायकः अनामिकाभ्यां नमः। ॐ वं बीजार्थश्च कण्ठं मे अक्षयक्षयकारकः कनिष्ठिकाभ्यां नमः। ॐ रां बीज वाच्यो हृदं पातु मे कपिनायकः करतलक्कर पृष्ठाभ्यां नमः। कवचम्भः। ॐ वं बीजं कीर्तितः पातु बहु मे चाञ्जनीसुतः। ॐ ह्रां बीजं राक्षसेन्द्रस्य दर्पः पातु राक्षसदम्। मम बीजमयि मध्यं मे पातु लङ्काविदहकः। ह्रीं बीजधरो गुह्यं मे पातु देवतावन्दितः। रं बीजात्मा सदा पातु चोरु मे वार्गीलङ्घन। सुग्रीव सचिवः पातु जानुनी मे मानस्वः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो चामाग्ने क्षत्रियान् कृत। दक्षिणे नारसिंहस्तु नैऋत्यं गणनायः। वारुण्यां दिशि मां व्यात् खगवक्त्रो हरीश्वरः। वायव्यं भैरवमुखः कौरवेयं पातु मे सदा। क्रोधस्यः पातु मां नित्यं मीशान्यां रुद्ररूपधृक्। रामस्तु पातु मां नित्यं सौम्यरूपी महाभुज। एकादशमुखस्य दिव्यं वै कीर्तितं मया
रक्षोधनं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्रं शत्रु सम्पत्तिमर्दनम् स्वर्गपवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचं ज्ञात्वा मन्त्रसिद्धिर्न जायते। अथ फलश्रुतिः चत्वारिंशत्सहस्राणि पठेच्छुत्तात्मना नरः एकवारं पठे नित्यं कवचसिद्धिदं महत् द्विवारं वा त्रिवारं वा पठादयुष्माप्नुयात् कर्माद्येकादशादेवमावर्तन कृतात्सुधिः वृषान्ते दर्शनं साक्षलभते नात्र संशयः यं यं चिन्तयति कामं तं तं प्राप्नोति पुरुषः ब्रह्मदीप्तिमेताति त्वाग्रे कथितं महत् इत्येवमुक्तित्वकवचं महर्षिस्तुष्णी बभ्रुवेदुमुखी निरीक्षय सहृष्टचित्तापि तदा तदीये पादौ नामाति मुदा स्वभ्रतः। इति श्री एकादश हनुमान्मुखी सम्पूर्णम्।